விருச்சிக ராசி, விருச்சிக லக்னம். அதாவது விசாகம் 4ஆம் பாதம், அனுஷம் கேட்டை நட்சத்திரம் உடையவர்கள் விருச்சிக ராசிக்காரர்கள் அல்லது இந்த விருச்சிகத்தை லக்னமாக கொண்டவர்கள் கேட்க வேண்டிய ஸ்லோக மந்திரங்கள். வியவகாரான் தித்ருக்ஷுஸ்து பிராமணைஹி சகபார்த்திவக மந்திரஜைர் மந்திரிபிஸ்சைவ விநீதக பிரவிஷேத் சபாம் தத்ராசீனஸ்திதோ வா அபி பாணிமுத்யம்ய தக்ஷிணம் விநீதவேஷாபரணக பஸ்யேத் கார்யாணி கார்யினாம். பிரத்யகம் தேசதிருஷ்டைश्च சாஸ்திரதிருஷ்டைश्च ஹேதுபிः அஷ்டாதசசு மார்கேஷு நிபத்தானி பிருதக் பிருதக் தேஷாமாத்யம் ருணாதானம் நிக்ஷேபோ ஸ்வாமி விக்ரயः சம்பூய ச சமுத்தானம் தத்தத்யானப்பகர்ம ச வேதனஸ்யைவ சாதானம் சம்விதஸ்ய வதிக்ரமः கிரய விக்ரயானோ சயோ விவாதகா சுவாமி பாலயோः சீமா விவாத தர்மஸ்ச பாருஷ்யே தண்டவாச்சிகே ஸ்தேயம் ச சாகசம் சைவ ஸ்திரீ சங்கிரகணமேவ ச ஸ்ரீ புந்தர்போ விபாகஸ்ச த்யூதமாக்வய ஏவ ச பதான் யஷ்டாதசைதானி விவகாரஸ்திதாவிக येषु स्थानेषु भूयिष्ठं विवादं चरदां नृणां धर्मं शाश्वतमाश्रित्य कुर्यात् कार्यविनिर्णयम् यदा स्वयं न कुर्यात् नृपतिः कार्यदर्शनं तदा नियुज्ञात् विद्वांसं ब्राह्मणं कार्यदर्शने सोऽस्य कार्याणि सम्पश्येद् सभ्यैरेव त्रिभिर्वृतः सभामेव प्रविश्य क्रयामासीनगा स्थित एव वा यस्मिन् देशे निषीदन्ति विप्रा वेदविदस्त्रयः राज्ञच्चाधिकृतो विद्वान् ब्रह्मणस्तां सभां विदुः धर्मो विद्धस्त्वधर्मेण सभां यत्रोपतिष्ठते शल्यं चास्य न गृह्णन्ति विद्धास्तत्र सभासदः सभां वा न प्रवेष्टव्यं वक्तव्यं वा समज्ञनम् अब्रुवन् विब्रुवन् वा अपि नरो भवति किल्बिषीः यत्र धर्मो ह्यधर्मेण सत्यं यत्रानृतेन च हन्यते प्रेक्षमाणानां हतास्तत्र सभासदः धर्म एव हतो हन्ति धर्मो रक्षति रक्षितः तस्मात् धर्मो न हन्तव्यो मानो धर्मो हतो अवदीत् पुरुषो हि भगवान् धर्मस्तस्य यः कुरुते ह्यलं त्वलं वृषलं तं विदुर्देवास्तस्मात् धर्मं न लोपयेत् एक एव सुहृद्धर्मो निधाने अप्यनुयाति यः शरीरेण समं नाशं सर्वमन्यति गच्छति पादो अधर्मस्य कर्तारं पादका साक्षिणं रुच्छति पादका सभासदका सर्वान् पादो राजा न मृच्छति राजा भवत्यनेनास्तु मुच्यन्ते च सभासदका येनो गच्छति कर्तारं निन्दार्हो यत्र निन्द्यते जातिमात्रोपजीवी वा कामं स्यात् ब्राह्मणब्रुवः धर्म प्रवक्ता नृपतेर्न सूत्रः कथञ्चनः यस्य शूद्रस्तु कुरुते राज्ञो धर्म विवेचनं तस्य सीदति तत्राष्ट्रं पंगे गौरिवपस्यतः यद्राष्ट्रं शूद्रभूयिष्ठं नास्तिकाग्रान्तमद्विजं विनश्यद्यासु तद् कृष्णं दुर्भिक्षौ व्याधिपीडितम् धर्मासनमधिष्ठाय संवीतांगः समाहितः प्रणम्य लोकपालेभ्यः कार्यदर्शनमारभेत् अर्थानर्थावुभौ भूत्वा धर्मा धर्मे च केवलौ
वर्णक्रमेण सर्वाणि पश्येत् कार्याणि कार्यिणां भाग्यैर्भावयत् लिङ्गैर्भावमन्तर्गतं नृणां स्वरवर्णैङ्गिदाकारैश्चक्षुषा चेष्टितेन च आकारैरिङ्गितैर्गत्या चेष्ट्या भाषितेन च नेत्रवक्त्रविकारैश्च गृह्यते अन्तर्गतं मनः बालदायादिगं रिक्तं तावद्राजा अनुपालयेत् यावत् स स्यात् समावृत्तो यावच्चातीतशैशवः वसा अपुत्रासु चैवं स्याद्रक्षणं निष्कुलासु च पतिव्रतासु च स्त्रीषु विधवास्वादुरासु च जीवन्तीनां तु तासां ये तदरेयुः स्वबान्धवाः तां शिष्याच्चौरदण्डेन धार्मिकः पृथिवीपतिः प्रणष्टस्वामिगं रिक्तं राजा त्रयब्दं निधावयेत् अर्वाक्त्रयब्दाद्धरेत् स्वामी परेण नृपतिर्गरेत् मम इदमिति यो ब्रूयात् सो अनुयोज्ञो यदा विधि संवाद्यरूपसंख्यादीन् स्वामी तद्द्रव्यमर्हति अवेदयानो नष्टस्य देशं कालं च तत्त्वतः वर्णं रूपं प्रमाणं च तत्समं दण्डमर्हति आदरीदाक्षषड्भागं प्रनष्टादिगदां नृपः दशमं द्वादशं वा अपि सदां धर्ममनुस्मरन् प्रनष्टादिगतं द्रव्यं दिष्टेद्युक्तैरधिष्ठितं यांस्त्र चौरान् गृह्णीयात्तान् राजैवेन गादयेत् ममायमिति यो ब्रूयान्निधिं सत्येन मानवः तस्यादधीतषड्भागं राजा द्वादशमेव वाग अनृतं तु वदन् दण्ड्यगस्ववित्तस्यां समष्टमं तस्यैव वा निदानस्य संख्यया अल्पीयसीं कलां विद्वांस्तु ब्राह्मणो दृष्ट्वा पूर्वोपहि निहितं निधम् अशेषतो अप्यादधीत सर्वस्यादि पदिर्हि सखा यं तु पश्यन्निधिं राजा पुराणं निहितं चिदौ तस्माद्विजेभ्यो दत्त्वा अर्थमर्थं कोशे प्रवेशयेत् निधीनां तु पुराणानां धातूनामेव चक्षिदौ अर्थभाग्रक्ष नाद्राजा भूमे रदिपतिर्हि सखा दातव्यं सर्ववर्णेभ्यो राज्ञो चौरहृदं धनं राजा तदुपयुज्ञानश्चौरस्याप्नोति किल्बिषं जातिजानपदान् धर्मान् श्रेणीधर्मांश्च धर्मविद् समीक्ष्य कुलधर्मांश्च स्वधर्मं प्रतिपादयेत् स्वानि कर्माणि कुर्वाणा दूरे सन्तो अपि मानवाः प्रिया भवन्ति लोकस्य स्वे स्वे कर्मण्यवस्थिताः नोत्पादयेत् स्वयं कार्यं राजा नाप्यस्य पूरुषः न च प्रापितमन्येन क्रसदत्तं कथं चणग यदा नयद्यसृक्पादैर्मृगस्य मृगयुगूपदं नयेत्तथानुमानेन धर्मस्य नृपतिः पदम् सत्यमर्थं च सम्पश्येदात्मानमतः साक्षिणः साक्षिणं देशं रूपं च कालं च व्यवहारविधौ स्थितः सद्भिराचरितं यस्याद्धार्मिकैश्च द्विधादिभिः दत्ते सकुलजातीनामवृद्धं प्रकल्पयेत् अधमर्णार्थसिद्ध्यर्थमुत्तमर्णेन चोदितः तावयाद्धनिकस्यार्थमधमर्णात् विभावितं यैर्यैरुपायैरर्थं स्वं प्राप्नुयादुत्तमर्णिकः तैर्तैरुपायैः संगृह्य दापयेदमर्णिकं धर्मेण व्यवहारेण चलेन चरितेन च प्रयुक्तं साधयेदर्थं पंचमेन बलेन च य स्वयं साधयेदर्थमुत्तमर्णो अधमर्णिकात् न स राज्ञा अभियोक्तव्यस्वकं संसाधयन् धनम् अर्थे अपव्यमानं तु करणेन विभावितं धावयेद्धनिकस्यात्तं दण्डलेशं च शक्तिदः अभक्नवेधर्मणस्य देहीद्युक्तस्य संसदि
अभियोक्तादिशेद्दास्यं करणं वा अन्यदोद्दिशेद् अदेश्यं यश्च दिशति निर्दिश्यावह्नुते च यः यश्चादरोत्तरणार्थान् विगीतान्नावबुध्यते अपदिश्यापदेश्यं च पुनर्यस्त्वपादावदिः अपदिश्यापदेशं सम्यक् प्रणीहितं चात्तं पृष्ठगः सन्नाभिनन्दति असंभाष्य साक्षिभिश्च देशे संभाषते मिदग निरुच्यमानं प्रश्नं च नेच्छेत्यश्चाभिनिष्पदेद् ब्रूहीत्युक्तस्य न ब्रूयादुक्तं च न विभावयेत् न च पूर्वापरं विद्यात् तस्मादर्थात् सहीयते साक्षिणगः सन्ति मेत्युक्त्वा दिशेत्युक्तो दिशेन्न यज्ञातारः सन्ति मेत्युक्त्वा धर्मस्तकारणैरेतरिहीनं तमभिनिर्दिशेत् अभियोक्ता न चेत् ब्रूयात् बद्ध्यो दण्डस्य धर्मतः पन्त्यो दण्डश्च न चेत् त्रिवक्षाद् प्रभूयात् धर्मं प्रतिभा पराजिरग यो यावत् निघ्नुभीतार्थं मिथ्या यावदिवा वदेत् तौ नृपेण ह्यधर्मज्ञौदाप्यौ तद्विधि गुणं दमं पृष्टो अपव्ययमानस्तु कृतावस्तोदनेक्षिणा त्रयवरैः साक्षिभिर्भाव्यो नृपब्राह्मणसंनिधौ यादृशादनिभिः कार्या व्यवहारेषु साक्षिणः धातुसान् सम्प्रवक्ष्यामि यथा वाच्यं हृदं च दैः गृहीणः पुत्रिणो मौलाः क्षत्रवित्सूत्रयोनयः अत्युक्ताः साक्ष्यमर्हन्ति न केचिदनापदीः आप्ताः सर्वेषु वर्णेषु कार्याः कार्येषु साक्षिणः सर्वधर्मविदो लुब्धा विपरीतांस्तु व्रजयेत् नार्थसम्बन्धिनो नाप्ता न सखाया न वैरिणः न दृष्टदोषाः कर्तव्या न व्यात्यार्था न दूषिताः न साक्षी नृपतिः कार्यो न कारुककुशीलवौ न श्रोत्रियो न लिङ्गस्थो न सङ्केप्यो विनिर्गतः नाद्यदीनो न वक्तव्यो न दस्युर्न विकर्मकृत् न वृद्धो न शिशुर्न गोनान्त्यो न विकलेन्द्रियः नार्तो न मत्तो नोन्मत्तो न क्षुद्रुष्णोपपीडितः न श्रमार्तो न कामार्तो न क्रुद्धो नापि तस्करः स्त्रीणां साक्ष्यं स्त्रियः कुर्युः द्विजानां सदृशाद्विजाः शूद्राच्च सन्तशूद्राणां मन्त्यानामन्त्ययोनयः अनुभावीतु यः कश्चित् कुर्यात् साक्ष्यं विवादिनाम् अन्तर्वेस्मन्यरण्ये वा शरीरस्यापि चात्यये स्त्रिया अप्यसम्भावे कार्यं बालेन स्थविरेण वा शिष्येन बन्धुना वा अपिदासेन पृथगेन वा बालवृद्धातुराणां च साक्ष्येषु वदतां मृषा जानीयादस्थिरां वाचमुत्सिक्तमनसां तदाह सागसेषु च सर्वेषु स्थेयसङ्ग्रगणेषु च वाग्दण्डयोश्च वारुष्येण परीक्षेण साक्षिणः बहुत्वं परिगृह्णीयात् साक्षिद्वैतेन राधिभः समेषु तु गुणोत्कृष्टान् गुणिद्वैतद्विजोत्तमान् समक्षदर्शनात् साक्ष्यं श्रवणाश्चैव सिद्ध्यति तत्र सत्यं ब्रुवन् साक्षी धर्मार्थाभ्यां न हीयते साक्षी दृष्टश्रुता धन्यद् विब्रुवन्नार्यसंसदिः अवाङ्नरकमप्येति प्रेत्य स्वर्गाश्च हीयते यत्रा निबद्धो अवीक्षेद शृणुयाद्वा अपि किंचन पृष्ठद्रापि तद्ब्रूयाद्यदा तृष्टं यदा श्रुतम् एको अलुब्धस्तु साक्षी स्याद्भग्वेगः सुस्यो अभिनस्त्रियः स्त्रीबुद्धेरस्थिरत्वात्तु दोषैश्चान्ये अपि ये वृताः स्वभावेनैव यद्ब्रूयुस्तद् ग्राह्यं व्यावहारिकम् अतो यदन्यद्विब्रूयुर्धर्मात्तं तदवार्तकम् सभान्तकः साक्षिणः प्राप्ता नर्धि प्रत्यर्थि संनिधौ
प्राड् विभागो अनुयुज्ञीत विधिना अनेन सान्त्वयन् यद्वयोरणयोर्वेत्तकार्ये अस्मिन् चेष्टिदं मितः तद् ब्रूद सर्वं सत्येन युष्माकं ह्यत्र साक्षिदाः सत्यं साक्ष्ये ब्रुवन् साक्षी लोकान् आप्नोत्य पुष्कलान् इह चानुत्तमां कीर्तिं वागेशा ब्रह्मपूजिताः साक्ष्ये अनृतं वदन् पाशैर्बध्यते वारुणैर्पुरुषं विवसका सदमा जातिस्तस्मात् साक्ष्यं वदेद्रुतं सत्येन पूज्यते साक्षी धर्मः सत्येन वर्धते तस्मात् सत्यं हि वक्तव्यं सर्ववर्णेषु साक्षिभिः आत्मैव ह्यात्मनः साक्षी गतिरात्मा तदा आत्मनः मा अपवंस्तागा स्वमात्मानं नृणां साक्षिणमुत्तमम् मन्यन्ते वै पापकृतो न कश्चित् पश्यतीति नः तांस्तु देवाः प्रपश्यन्ति स्वस्यैवान्तरपूरुषः द्यौर्भूमिरापो हृदयं चन्द्रार्काग्नियमानिशाः रात्रिः सन्ध्ये च धर्मश्च वृत्तज्ञाः सर्वदेहिनां देवब्राह्मणसां निध्ये साक्ष्यं पृश्चेत् द्विजान् उदङ्मुखान् ब्राङ्मुखान् वा पूर्वाग्ने वै शुचिकी शुचीन् ब्रूहीति ब्राह्मणं पृच्छेत् सत्यं ब्रूहीति पार्थिवं गोपीजकाञ्चनैर्वैश्यं शूद्रं सर्वैस्तु पातकैः ब्रह्मज्ञो ये स्मृता लोका ये च स्त्रीबालकादिनः मित्रदृगकृतघ्नस्य ते देस्युर्भृपतो मृषाः जन्म प्रकृतियुक्तिं चित् पुण्यं वत्र त्वया कृतं तत्ते सर्वं सुनो गच्छेद्यदि ब्रूयास्त्वमन्यताः एको अकमस्मीत्यात्मानं यस्त्वं कल्याणमन्यसे नित्यं स्थितस्ते हृद्येष पुण्यपापैक्षिता मुनिः यमो वैवस्वतो देवा यस्तवैष हृदि स्थितः तेन चेद विवादस्ते मा गङ्गां मा कुरून् गमः नग्नो मुण्डः कपालेन च भिक्षार्थी क्षुत्पिपासितः कपाली अन्धः शत्रुकुलं गच्छेत्यः साक्ष्यमनृतं वदेत् अवाक्षिरास्तमस्यन्ते किल्बिषी नरकं व्रजेत् यः प्रश्नं विदतं ब्रूयाद् पृष्टः सन् धर्मनिश्चये अन्धो मत्स्यानि वास्नादि स नरकण्टकैः सह यो भाषते अर्थवैकल्यमप्रत्यक्षं सवां गतः यस्य विद्वान् गिवदर्ह क्षेत्रज्ञो नाभिशङ्कते तस्मान्न देवाः श्रेयांसं लोके अन्यं पुरुषं विदुः यावतो बान्धवान् यस्मिन् हन्ति साक्ष्ये अनृतं वदन् तावदः संख्यया तस्मिन् शृणु सौम्यानुपूर्वशः पञ्चपञ्च पस्वनृते हन्ति दश हन्ति कवानृतेः सदमस्वानृते हन्ति सहस्रं पुरुषानृतेः हन्ति जातान जातां च हिरण्यात्ते अनृतं वदन् सर्वं भूमि अनृते हन्ति मास्म भूमि अनृतं वदीः अप्सु भूमि वदित्यागु स्त्रीणां भोगे च मैथुने अब्जेषु चैव रत्नेषु सर्वेष्वस्म मयेषु च एतान् दोषान् वेक्षत्वं सर्वान् रुदभाषणे यथा श्रुतं यथा दृष्टं सर्वमेव अञ्जसा पदः घोररक्षकान् वाणिजिगांस्तदा कारुकुशीलवान् प्रेष्यान् वार्दुषीकां चैव विप्रान् शूद्रवदाचरेत् तद्वदन् धर्मतो अर्थेषु जानन्नप्यन्यता नरः न स्वर्गाच्यवदे लोकाद्दैवीं वाचं वदन्ति तां शूद्रविक्षत्रविप्राणां यत्र ऋतोक्तौ भवेत् वदः तत्र वक्तव्यमनृतं दधि सद्यात् विशिष्यते वाग्दैवद्यैश्चरुवीर्यजरंस्ते सरस्वतीम् अनृतस्यैन शस्तस्य कुर्वाणा निष्कृतिं परां कूष्माण्डैर्वा अपि जुगुयात् घृतमग्नौ यथा विधिः उदिद्यदृचा वा वारुण्यादृचेनाब्दैवतेन वा
त्रिवक्षादब्रूवन् साक्ष्यं ऋणादिषु नरो अगतक तत्ऋणं प्राप्नुयात् सर्वं दशबन्धं च सर्वतः यस्य दृश्येत सप्तागादुक्तवाक्यस्य साक्षिणः रोगो अग्निज्ञादिमरणं ऋणं दाप्योदमं च सः असाक्षिकेषु दुर्तेषु मिदो विपदमानयोगो अविन्दं सत्वदगः सत्यं सपदेनापि लम्बयेत् महर्षिभिश्च देवैश्च कार्यात्तं सपदाः कृताः वसिष्ठश्चापि शपथं सेवे वैजवने नृपेगे न वृथा शपथं कुर्यात् स्वलभ्यप्यर्थ नरो बुधः वृथा हि शपथं कुर्वन् प्रेत्य चैक च नश्यति कामिनीषु विवाहेषु गवां भक्षे तदेन्दने ब्राह्मणाप्युपपत्तौ च शपथ नास्ति पातकम् सत्येन सावयेत् विप्रं क्षत्रियं वाहनयुधैः गोपीजगाञ्चनैर्वैश्यं शूद्रं सर्वैस्तु पादकैः अग्निं वाहारयत नमप्सु चैनं निमज्जयेत् पुत्रदारस्य वाप्येनं शिरांसि स्पर्शयेत् पृथक् अमिद्दोणद्दगद्यग्निरापो नोन्मज्जयन्ति च न चातिं रुच्यति क्षिप्रं सज्ञेयः सपद शुचीगी वत्सस्य ह्यभीसस्तस्य पुरा भ्रात्रा यवीयसा नाग्निर्ददाह रोमापि सत्येन जगतः स्पशः यस्मिन् विवादे तु कौटसाक्ष्यं कृतं भवेत् तत्तद् कार्यं निवर्तेत कृतं चाप्य कृतं भवेत् लोभान्मोदात् भयात् मैत्रात् कामात् क्रोधात् तदैव च अज्ञानात् बालाभावात् स साक्ष्यं विततमुच्यते येषा मन्यतमे स्थाने यः साक्ष्यमनृतं वदेत् तस्य दण्डविशेषांस्तु प्रवक्ष्याम्यणुपूर्वशः लोभात् सहस्रं दण्डयस्तु मोहात् पूर्वं तु सागसं भयात् द्वौ मध्यमौ दण्डौ मैत्रात् पूर्वं चतुर्गुणं कामात् दशगुणं पूर्वं क्रोधात् तु त्रिगुणं परम् अज्ञानात् द्वेषदे पूर्णे बालि स्यात् सदमे वतुः एतान् गुगु कौडसाक्ष्ये प्रोक्तान् दण्डान् मनीषिभिः धर्मस्य व्यभिचारात्तमधर्म नियमाय च कौडसाक्ष्यं तु कुर्वाणं स्त्रीनुवर्णान् धार्मिको नृपः प्रवासयत् दण्डयित्वा ब्राह्मणं तु विवासयत् दशस्थानानि दण्डस्य मणुः स्वयंभुवो अब्रवीत् त्रिषु वर्णेषु यानि सुरक्षतो ब्राह्मणो व्रजेत् उपस्थमुदरं जिह्वा हस्तौ पादौ च पञ्चमं चक्षुर्नासा च कर्णौ च दनं देहस्तदैव च अनुबन्धं परिज्ञाय देशकालौ च तत्त्वतः सारापराधो चालोक्यदण्डं दण्डयेषु पादयेत् अधर्मदण्डनं लोके यशोक्नं कीर्तिनाशनम् अस्वर्ग्यं च परद्रावि तस्मात् तद् परिवर्जयेत् अदण्ड्यान् दण्डयन् राजा दण्ड्यां चैवाप्तदण्डयन् अयसो मगधाप्नोति नरकं चैव गच्छति वाग्दण्डं प्रथमं कुर्यात् दिग्दण्डं तदनन्तरं तृतीयं धनदण्डं तु वधदण्डमतः परं वदेनापि यथा तान् निगृहीतुं न शक्नुयात् तदेषु सर्वमप्येतद् प्रयुज्येतच्चतुष्टयम् लोकसंव्यवहारात्तं यागसज्ञाः प्रतिता भुवि ताम्ररूप्यस्वर्णानां तागा प्रवक्ष्यां यशेषतः जालान्तरगते बाणौ यस्सूक्ष्मं दृश्यते रजः प्रथमं तद् प्रमाणानां त्रसरेणुं प्रचक्षदेः त्रसरेण वा अष्टौ विज्ञेया लिक्षैकपरिमाणतः ता राजसर्षभस्तिस्रस्ते त्रयो गौरसर्षभः सर्षभागाषट्यवो मध्यस्त्रियवं द्वेगकृष्णलं पञ्चकृष्णलको माशस्ते स्वर्णस्तु षोडशः फलं स्वर्णाश्चत्वारः फलानि धरणं दशः द्वे कृष्णले समुद्रदे विज्ञेयो रौप्यमाशकः ते षोडश स्यात् धरणं पुराणश्चैव राजतः
कार्षापणस्तु विज्ञेयस्ताम्रिककार्षिककापणः तरुणानीतसज्ञेयस्सुतमानस्तु राजतः चतुगु सौवर्णिको निष्को विज्ञेयस्तु प्रमाणतः पणानां द्वे स्वदेशार्धे प्रथमः साकसस्मृतः मध्यमः पञ्चविज्ञेयः सहस्रं त्वेव चोत्तमः ऋणे देये प्रतिज्ञाते पञ्चकं सदमर्गति अवग्नवे तद् विगुणं तन्मनोरणुशासनं वसिष्ठविगितां वृत्तिं सृजेत् वित्तविवर्धिनम् अशीतिभागं गृह्णीयान् मासाद्वार्दुषिकका सतेः द्विकं सदं वा गृह्णीयात् सदां धर्ममनुस्मरन् द्विकं सदं हि कृघ्नानो न भवत्यर्थ किल्बिषीः द्विकं त्रिकं चतुष्कं च पञ्चकं च सदं समं मासस्य वृद्धिं गृह्णीयाद्वर्णा नामनुपूर्वशः न त्वेवादौ सोपकारे कौसीदीं वृद्धिमाप्नुयात् न चादेहे कालसम्रोधाद् निसर्गो अस्ति न विग्रह न भोक्तव्यो बलदादिर्विज्ञानो वृद्धिमुत्सृजेत् मूल्येन तोषयेच्चैनमादिस्तेनो अन्यथा भवेत् आदिश्चोपनिधिश्चोपौ न कालात्ययमर्गतः अवकार्य उपवेदां तौ दीर्घकालमवस्थितौ सम्प्रीत्या पूज्यमानानि न नश्यन्ति कदाचनः धेनुरुष्ट्र वहन्नस्व यश्च दम्भ्यः प्रयुज्यते युक्तिं चित्तस वर्षाणि संनिधौ प्रेक्षते धनीः पूज्यमानं परैः तूष्णीं न तद् लब्धुमर्गतिः अजडश्चेदपोगण्डो विषये चास्य पूज्यते भग्नं तद् व्यवहारेण भोक्ता तद् द्रव्यमर्गति आदिः सीमापालधनुर्निक्षेपो निधिः स्त्रियः निक्षेपौपनिधिः राजस्वं श्रोत्रियस्वं च न भोगेन प्रणश्यति यस्वामिना अननुज्ञातमादिं भुङ्क्ते अभिचक्षणः तेनार्धवृद्धिर्मोक्तव्या तस्य भोगस्य निष्कृतिः कुसीदवृद्धिर्त्वैगुण्यं नात्यदि सकृदा कृताः धान्ये सदे लवे वाक्ये नादिक्रामदि पञ्चतां कृतानुसारादधिका व्यतिरिक्ता न सिद्ध्यति कुसीदपदमाहुस्तं पञ्चकं सदमर्गति नादिसांवत्सरीं वृद्धिं न चादृष्टां पुनर्गरेत् चक्रवृद्धिकालवृद्धिकारिता कायिका च याग ऋणं दातुमशक्तो यः कर्तुमिश्चेत् पुनः क्रियां स दत्त्वा निर्जितां वृद्धिं करणं परिवर्तयेत् अदर्शयित्वा तत्रैव हिरण्यं परिवर्तयेत् यावदी सम्भवेद् वृद्धिस्तावतीं दातुमर्हति छत्रवृद्धिं समारूढो देशकालव्यवस्थितः अधिग्रामन् देशकालौ न तत्फलभवाप्नुयात् समुद्रयानकुशला देशकालात् तदर्शिनः स्थापयन्ति तु यां वृत्तिं सा तत्राधिगमं प्रदिः यो यस्य प्रतिभूस्तिष्ठ दर्शनायैकमानवः अदर्शयन् सदं तस्य प्रयच्छ स्वदृढम् प्रादिभाव्यं वृतादानमाक्षिकं सौरिगां च यद् दण्डशुल्कावशेषं च न पुत्रो दातुमर्हति दर्शनप्रादिभाव्ये तु विधिः स्यात् पूर्वचोदितः दानप्रतिभुवि प्रेतादायादानपि तापयेत् अदातरि पुनर्दाता विज्ञातप्रकृहूतावृणं पश्चात् प्रतिभुवि प्रेते परीप्सेत् केन हेतुनाः निरादिष्टधनश्चेत् प्रतिभूः स्यादलन्दनः सुदनादेव दत्तध्यान्निरादिष्ट इति स्थितिः मत्तोन्मत्तार्थाद्यधीनैर्बालेन स्थविरेण वा असम्बद्धकृतश्चैव व्यवहारो न सिद्ध्यति सत्यानभाषा भवति यद्यपि स्यात् प्रतिष्ठिताः बहिश्चेद्भाष्यते धर्मात् नियतात् योगादमनविक्रीतं योगदानप्रतिग्रहं यत्र वा अप्युपदिं पश्यात् तद् सर्वं विनिवर्तयात् गृहीता यदि दृष्टः स्यात् कुटुम्बार्थे कृतो व्ययः
दातव्यं बान्धवैस्तस्यात् प्रविभक्तैरपि स्वतः कुटुम्बार्थे अद्य दीनो अपि व्यवकराम्यमाचरेत् स्वदेशे वा विदेशे वा न्यायान्न विचालयेत् बलात् दत्तं बलात् भुक्तं बलात् त्यज्याविलेखितं सर्वान् बलकृतानर्थान् कृतान् मनुब्रवीत् त्रयपरार्थे क्लिश्यन्ति साक्षिणः प्रतिभूकुलं चत्वारस्तूपचीयन्ते विप्र आड्यो वणिनृपः अनादेयं नादतीद परीक्षीणो अभिपार्थिवः न चादेयं संवृद्धो अभिसूक्ष्ममप्यर्थमोत्सृजेत् अनादेयस्य चादानादादेयस्य च वर्जनात् दौर्बल्यं ज्ञाप्यते राज्ञस्य प्रत्यैः च नश्यति स्वादानाद्वर्ण संसर्गात्मबलनावलानां च रक्षणात् बलं संजायते राज्ञस्य प्रत्यैः च वर्धते तस्माद्यम इव स्वामी स्वयं हित्वा प्रिया प्रिय वर्तेदयाम्यया वृद्ध्या जितक्रोधो जितेन्द्रियः यस्वधर्मेण कार्याणि मोहाद् कुर्यान्नरादिवः अचिरात्तं दुरात्मानं वशे कुर्वन्ति शत्रवः कामक्रोधौ तु संयम्य यो अत्तानुधर्मेण पश्यति प्रजास्तमनुवर्तन्ते समुद्रमिव सिन्धवः यः साधयन्तं चन्देन वेदयेत् धनिकं नृप स राज्ञा तद् चतुर्भागं दाप्यस्तस्य च तद् धनं कर्मणा अभिसमं कुर्यात् धनिकायादवर्णिकः समो अवकृष्टजातिस्तु तद् या श्रेयांस्तु तद् शनैः अनेन विधिना राजामितो विपदतां नृणां साक्षि प्रत्ययच्चित्तानि कार्याणि समतां नयेत् कुलजे वृत्तसम्पन्ने धर्मज्ञे सत्यवादिनि मगापक्षे धनिर्यार्ये निक्षेपं निक्षिपेत् बुधः यो यदा निक्षिपेत् तस्य यमर्थं यस्य माणवः स तदैव ग्रहीतव्यो यदा दायस्तदा ग्रहः यो निक्षेपं यास्यमानो निक्षेप्तुर्न प्रयच्छति स यास्यगा प्राड्विभागेन तत्निषेप्तु रसं निदौ साक्ष्यभावे प्रणिधिर्वयोरूपसमन्वितैः अपदेशैश्च यस्य हिरण्यं तस्य तत्त्वतः स यदि प्रतिपत्येत यदान्यस्तं यतः कृतं न तत्र विद्यते किंचित् यत्परैरपि योज्यते तेषां न तद् याद्यदि तु तदिरण्यं यथा विधिः उभौ निगृह्यताप्यस्यादिति धर्मस्य धारणाः निक्षेपो निधि नित्यं न देयौ प्रयन्नन्तरे नश्यतो विनिपादे तावनिपादे त्वनाशिनौ स्वयमेव तु यौ दत्यान् मृतस्य प्रत्यनन्तरे न स राज्ञा अभियोक्तव्यो निक्षेप्तुश्च बन्धुभिः अचलेनैव चान्विच्छेत्तमर्थं प्रतिपूर्वकं विचार्य तस्या वा वृद्धं साम्नैव परिसादयेत् निक्षेपेष्वेषु सर्वेषु विधिः स्यात् परिसाधने समुद्रेणाप्नुयात् किं चित्यति तस्मान्न संहरेत् चौरर्घृतं जलेनोडमग्निना दग्धमेव वा न दत्यात्यदि तस्मात् स नः संहरति किञ्चनः निक्षेपस्यापकर्तारमनिक्षेप्तारमेव च सर्वैरुपायैरन्विच्छेत् शपथैश्चैव वैदिकैः यो निक्षेपं नार्पयति यश्चानिक्षिप्य याचते तावुभौ चौरवत्सास्यौदाप्यौ वा तद् समं दमम् निक्षेपस्यापहर्तारं दत्समुन्दापयद्दमं ततो वणिति हर्तारमभिषेण पार्थिवः उपदाभिश्चय कश्चिद्भरद्रव्यं हरेन्नरः सकया यका सकन्तौ यका प्रकाशं विविधैर्वदैः निक्षेपो यकृतो येन यावां च कुलसंनिधौ तावानेव स विज्ञेय विब्रुवन् दण्डमर्गति
मिदो दायत् कृतो येन गृहीतो मिद एव वा मिद एव प्रदातव्यो यथा दायस्तदा ग्रहः निक्षिप्तस्य धनस्यैवं प्रीत्योपनिहीतस्य च राजा विनिर्णयं कुर्यात् दक्षिण्वन्यासदारिणं विक्रीणीते परस्य स्वं यो अस्वामी स्वाम्यसम्मतः नदं नयेत साक्ष्यं तुस्तेन मस्तेन मानिनम् अवगार्योपवेच्चैव सान्वयः षट्शतं तमं निरन्वयो अनपसरग प्राप्तः स्यात् चौरकिल्बिषिम् अस्वामिना कृतो यस्तु दायो विक्रय एव वा अकृतः सदु विज्ञेयो व्यवहारे यथा स्थितिः संभोगो दृश्यते यत्र न दृश्येदागमः क्वचित् आगमकारणं तत्र न संभोग इति स्थितिः विक्रयाद्योदनं किंचित् गृह्णीयात् कुलसंनिधौ क्रयेण स विसुत्तं हि न्यायतो लभते धनम् अत मूलमणा कार्यं प्रकाशक्रय सोदितः अदन्त्यो मुच्यते राज्ञा नाष्टिको लभते धनम् लभते धनम् नान्यदन्येन संसृष्टरूपं विक्रयमर्हति न चासारं न च न्यूनं न दूरेण विरोहितम् अन्यां चेद्दर्शयित्वा अन्यावोडुकन्या प्रदीयते उपेदयेकशुल्केन वगेदित्य प्रवीन् मनुः नोन्मत्ताया न कुष्टिन् விருச்சிக ராசி இரண்டாம் பாகம் முதல் பாகத்தின் தொடர்ச்சி. நோன்மத்தாயா ந குஷ்டின் யா நஜயா ஸ்பிருஷ்டமைதுனா பூர்வம் தோஷானபிக்யாப்ய பிரதாதா தண்டமிருகதி ருத்யதி விருதோ யஜ்ஞே ஸ்வகர்ம பரிகாபயேத் தஸ்ய கர்மானுரூபேண தேயோம்ச சககத்ருபிகி தட்சிணாசு ச தத்தாசு ஸ்வகர்ம பரிகாபயன் கிருஷ்ணமேவ லபேதாம் சமன்யேனைவ சக்காரயேத் यस्मिन् कर्मणि यास्तु स्युरुक्ताः प्रत्यङ्ग दक्षिणाः स एव ता आददीत भजेरन् सर्व एव वाग रथं हरेच्छात्वर्युर्ब्रह्मा अदाने च वाजिनं होता वा विहरेदस्वमुद्गाता चाप्यनक्रयेग सर्वेषामद्दिनो मुख्यास्तदर्थेनाद्दिनो अपरे तृतीयिनस्तृतीयांश्चाश्चतुर्थांश्चाश्च पादिनः संभूय स्वानि कर्माणि कुर्वद्भिरिगमानवैः अनेन विधियोगेन कर्तव्यां सप्रकल्पनाः धर्मार्थं येन दत्तं स्यात् कस्मैचित्याचते धनं पश्चाश्च न ददात् तस्यान्न देयं तस्य तद् भवेत् यदि संसादयेत् तत्तु दर्भात् लोभेन वा पुनः राज्ञादाप्य स्वर्णं स्यात् तस्य स्तेजस्य निष्कृतिः तत्तस्यैषधीता धर्म्या यथा वदनपक्रिया अत ऊर्तं प्रवक्ष्यामि वेदनस्यानपक्रियां मृदोनार्तो न कुर्याद्यो दर्भाद् कर्म यतोदिदं सदन्त्यगा कृष्णदान्यष्टौ न देयं चास्य वेदनम् आत्तस्तु कुर्याद् स्वस्थः सन् यदा भाषितमादितः स दीर्घस्यापि कालस्य तत् लभेदेव वेदनम् यदोक्तमार्तका सुस्थो वा यस्तद् कर्मण कारयेत् न तस्य वेदनं देयमल्पो न यस्यापि कर्मणः एष धर्मो अखिलेनोक्तो वेदनादानकर्मणः अत ऊर्ध्वं प्रवक्ष्यामि धर्मं समयभेदिनां यो ग्रामदेशशङ्कानां कृत्वा सत्येन संविदं विसंवदेन्नरो लोभाद्धं राष्ट्रादिविप्रभासयेत् निगृह्यत्तापयेच्चैनं समयव्यभिचारिणं चतुगो सुवर्णान् षण्निष्कांश्चतमानं चराजगम् एतद्दण्डविधिं कुर्यात् धार्मिकपृथिवीपतिः ग्रामजातिसमूहेषु समयव्यभिचारिणां क्रीत्वा विक्रीय वाक्यं चित्यस्यैहानुमशो भवेत् सो अंतर्दशात् द्रव्यं तद् याश्चैव ददीत वा परेण तु दशाकस्य न दत्यान्नाभिदापयेत्
आददानो तदच्चैव राज्ञो दण्ड्यौ सदानीषडे यस्तु दोषवतीं कन्यामणाख्याय प्रयच्छति तस्य कुर्यान् नृपो दण्डं स्वयं षण्णवतिं पणान् अकन्येति तु यः कन्यां ब्रूयाद् द्वेषेण मानवः स सदं प्राप्नुयाद् दण्डं तस्या दोषमदर्शयन् पाणिग्रहणिका मन्त्राः कन्यास्वेव प्रतिष्ठिताः नागन्यासूत्पच्छिण्ड्रूणां लुप्तधर्मक्रियाहिताः पाणिग्रहणिका मन्त्रानियतं दारलक्षणं तेषां निष्ठाद् विज्ञेया विद्वद्भिः सप्तमे पदे यस्मिन् यस्मिन् कृते कार्ये यस्येकानुसयो भवेत् तमनेन विधानेन धर्म्ये पदिनिवेशयेत् पशुषु स्वामिनां चैव बालानां च व्यतिक्रमः विवादं सम्प्रवक्ष्यामि यदा वद्धर्म तत्पदः दिवा वक्तव्यता बाले रात्रौ स्वामिनि तद्गृहे योगक्षेमे अन्यदा चेत्तु बालो वक्तव्यतामियात् गोपक्षीरभृतो यस्तु सद्दुग्याद्दशतो वरं गोस्वाम्यनुमते भृत्यगः सा स्यात् पाले अपृते पृथिगी नष्टं विनष्टं कृमिभिः स्वगतं विषमे मृदं हीनं पुरुषकारेण प्रदत्यात् पालयेव तु विकुष्यतु कृतं चौरैर्न पालो दातुमर्हति यदि देशे च काले च स्वामिनः स्वस्य संसदिः कर्णौ चर्म च वालांश्च बस्तिं स्नायुं च रोचनां पशुषु स्वामिनां दत्यान्मृदेष्वङ्गानि दर्शयेत् अचाविकेतु संवृद्धे मृगैः पालेद्वनायतिः यां प्रसज्य मृगो हन्यात् पाले तद् किल्बिषं भवेत् तासां चेदवरुद्धानां चरन्तीनां मिदोपने यामुत्प्लुत्य मृगो हन्यान्न बालस्तत्र किल्बिषीः तनूः सतं परीकारो ग्रामस्य स्यात् समन्ततः संव्यापादास्त्रयो वापि त्रिगुणो नगरस्य तुः तत्र परिवृतं धान्यं विगिंस्युः पशवो यदिः न तत्र प्रणयात् दण्डं नृपतिः पशुरक्षिणां वृत्तिं तत्र प्रकुर्वीद यामुष्ट्रो न विलोकयेत् चित्रं च वारयेत् सर्वं स्वसूकरमुखानुगं पदिक्षेत्रे परिवृते ग्रामान्तीये अथवा पुनः सबालशतदण्डार्गो विपालान् वारयेत् पशून् क्षेत्रेष्वन्येषु तु पशुः स्वपादं पणमर्गतिः सर्वत्र सुसदो देगा क्षेत्रियस्यैति धारणाक अनिर्दशाकां गां सूतां वृषान् देवपशूंस्तदा सबालान् वा विपालान् वा न दण्ड्यान् मनुरब्रवीत् क्षेत्रियस्यात्यये दण्डो बाधाद्दशगुणो भवेत् तदो अत्तदण्डो वृद्ध्यानाम् अज्ञानात् क्षेत्रिकस्य तु यदद्विधानमादिष्टेद्धार्मिकपृथिवीपतिः स्वामिनां च पशूनां च बालानां च व्यतिक्रमे सीमां प्रति समुत्पन्ने विवादे ग्रामयोर्द्वयोः ज्येष्ठमासिनयेत् सीमां सुप्रकाशेषु सेतुषु सीमा वृक्षांश्च कुर्वीदग्रोधास्वत्तहिं सुगान् शाल्मलीन् शालदालां च क्षीरिणश्चैव पादपान् गुल्मान् वेणूंश्च विविधान् समीवल्लीस्थलानि च सरान् गुप्चकुल्मांश्च तदा सीमान् हस्यति तडागान् युधपानानि वाप्य प्रस्रवणानि च सीमासन्धिषु कार्याणि देवतायतनानि च उपचन्नानि शान्यानि सीमालिङ्गानि कारयेत् सीमाज्ञाने नृणां वीक्ष्य नित्यं लोके विपर्ययम् अश्पणो अस्तीनीको वालां सुषान् भस्मकमालिकाः करीशमिष्टका अङ्गारांश्चर्करा वालुकास्तताक यानि चैवं प्रकाराणि कालात् भूमिर्न पक्षयेत् तानि सन्धिषु सीमायामप्रकाशानि कारयेत् एतैर्लिङ्गैर्नयेत् सीमां राजा विवदमानयोः पूर्वमुक्त्या च सरदमुदकस्यागमेन च यदि संशय एव स्यात् लिङ्गानापि विदर्शने साक्षी प्रत्यय एव स्यात् सीमावादविनिर्णयः ग्राम्यकुलानां च समक्षं सीम्नि साक्षिणः प्रष्टव्या सीमलिङ्गानि दयास्यैव विवादिनो
ते पृष्टास्तु यदा ब्रूयुः समस्तागा सीम्नि निश्चयं निबध्नीयात् तदा सीमां सर्वांस्तां शैव नामदगा शिरोभिस्ते गृहीतवोर्विंस्रग्विनो रक्तवासगा सुकृतैगीशा पितागा स्वैगी स्वैर्नय युक्ते समञ्जसं यदोक्तेन नयन्तस्ते भूयन्ते सत्यसाक्षिणः विपरीतं नयन्तस्तु दाप्यागास्युद्भीषतं दमम् साक्ष्यभावे तु चत्वारो ग्रामागा सामन्तवासिनः सीमाविनिर्णयं कुर्युः प्रयदा राजसंनिधौ सामन्तानामभावे तु मौलानां सीम्निसाक्षिणाम् इमानप्यनुयुज्यीतपुरुषान् वनगोचरान् व्याधां साकुणिकान् गोपान् कैवर्तान् मूलकानकान् व्यालग्राहा नुच्च वृद्धीनन्यांश्च वनचारिणः ते पृष्टास्तु यदा ब्रूयुः सीमा सन्धिषु लक्षणं तत्तदा स्थापयेद्राजा धर्मेण ग्रामयोर्द्वयोः क्षेत्रकूपतटागा नामा रामस्य गृह्य च सामन्तप्रत्ययो ज्ञेयः सीमासेतुवि निर्णयः सामन्ताश्चेत्मृषा प्रियुः सेतौ विपाततां नृणां सर्वे पृथक् पृथक् दण्ड्यो राज्ञा मध्यमवासगम् गृहं तडागमारामं क्षेत्रं वा भीषयाकरन् सदानि पञ्चदण्ड्यकः स्यादज्ञानाद्विषतोदमः सीमायामविषज्ञायां स्वयं राजैव धर्मविद् प्रतिषेद्भूमिमेकेषामुपकारादीति स्थितिः येषो अखिलेनाभिहितो धर्मः सीमाविनिर्णयः अत ऊर्ध्वं प्रवक्ष्यामि वाक्पारुष्यविनिर्णयम् सदं ब्राह्मणमाकृष्य क्षत्रियो दण्डमर्गदिः वैश्योऽप्यर्धशतं त्वयो वा शूद्रस्तु वदमर्गति पञ्चाशद् ब्राह्मणो दण्डयः क्षत्रियस्यापि संसनेः वैश्ये स्यादर्थपञ्चाशत् सूत्रे द्वादशकोदमः समवर्णे द्विजातीनां द्वादशैव यदिक्रमे वादेष्ववचनीयेषु तदेव द्विगुणं भवेद् एकजाति द्विजातींस्तु वाचा दारुणया क्षिपन् जिह्वायागा प्राप्नुयाच्चेदं जगन्यप्रभवो हि सखा नामजादिक्रगं द्वेषामभिद्रोहेण कुर्वतः निक्षेप्योऽयोमेकः सङ्कुज्ज्वलन्नास्येत् साङ्कुलेः धर्मोपदेशं दर्भेण विप्राणामस्य कुर्वतः सप्तमासे च यत्तैलं वक्त्रे श्रोत्रे च पार्थिवः सुदं देशं च जातिं च कर्मशरीरमेव च विततेन ब्रुवन् दर्पाद्दाप्यः स्याद्विशतं दमम् काणं वा अप्यथवा कञ्चमन्यं वा अपि तदाविधं तत्तेनाभिब्रुवन् दाप्यो दण्डं कार्षापणावरम् मातरं पितरं जायां भ्रातरं तनयं कुरुम् आक्षारयं सदं दाप्यकपन्तानं चाददद् गुरोः ब्राह्मणक्षत्रियाभ्यां तु दण्डकार्योऽभिजानतः ब्राह्मणे साकसपूर्वक्षत्रिये त्वेव मध्यमः विक्षूत्रयोरेवमेव स्वजातिं प्रति तत्त्वतः छेदवर्जं प्रणयनं दण्डस्यैति विनिश्चयः एष दण्डविधिः प्रोक्तो वाक्पारुष्यस्य तत्त्वतः अत ऊर्ध्वं प्रवक्ष्यामि दण्डपारुष्यनिर्णयम् येन केनचिदङ्गेन हिंस्याच्चेत् श्रेष्ठमुन्द्यजः चेत्तव्यं दत्तदेवास्य तन्मनोरनुशासनो पाणिमुद्यं यद्दण्डं वा पाणिश्चेदनमर्गति पादेन प्रगृह्ण कोपात् पादश्चेदनमर्गति सगासनमभिप्रेप्सुत्कृष्टस्यापकृष्टजः कट्यां कृताङ्गो निर्वास्यगा स्पृशं वा अस्यावकर्तयेत् अवनष्टिवदो दर्भात्वा वोष्टौ चेदयेन्नृपः अपमूत्रयदो मेट्रमवसर्दयतो गुदं केशुषु गृह्णुतो गस्तौ चेदयेद विचारयन् पादयोर्दाडिकायां च क्रीवायां वृषणेनोषु च त्वक्पेदकसदं दण्डो लोकितस्य च दर्शकः मां सवेद्दादून्निष्कान् प्रवास्यस्त्वस्तिभेदकः वनस्पतीनां सर्वेषाम् उपभोगो यथा यथा
यदा तदा तमःकार्यो हिंसायामिति धारणाः मनुष्याणां पशूनां च दुःखाय प्रकृते सति यदा यदा महद्दुःखं दण्डं कुर्यात् तदा तदा अङ्गावपीडनायां च वर्णयोशोणीतयोस्तदा समुद्दानभूयं दाप्यः सर्वदण्डमदापि वा द्रव्याणि हिंस्याद्यो यस्य ज्ञानदो अज्ञानदो अपि वा सदस्योत्पादयत् तुष्टिं राज्ञे दत्याश्च तत्समम् चर्मचार्मिकभाण्डेषु काष्ठलोष्टमयेषु मूल्याद् पञ्चगुणो दण्डः पुष्पमूलबलेषु च यानस्य चैव यादुश्च यानस्वामिन एव च दशादिवर्तनान्यागुशेषदण्डो विधीयते चिन्ननास्य भग्नयुगे दिर्यग् प्रतिमुखः गदेगे अक्षभङ्गे च यानस्य चक्रभङ्गे तदैव च छेदने चैव यन्त्राणां योग्द्ररंस्योस्तदैव च आक्रन्दे चाप्यवैहीदीनदण्डं मनुरब्रवीद् यत्रापवर्तते युक्तं वैगुण्यात् प्राजगस्य तु तत्र स्वामी भवेद् दण्ड्यो हिंसायां द्विसदं दमं प्राजगश्चेत् भवेदाप्तः प्राजगो दण्डमर्गधि युग्यस्तागा प्राजके नाप्ते सर्वे दण्ड्या सदं सदमो स चेत्तु परिसंवृत्त पशुभिर्वा रथेन वा प्रमापयेत् प्राणप्रदस्तत्र दण्ड अभिचारितः मनुष्यमारेण क्षिप्रं चौरवत् किल्बिषं भवेत् प्राणभृत्सु मगस् स्वर्धं गोकजोष्ट्रकयादिषु क्षुत्रकाणां पशूनां तु हिंसायां द्विषसो पंचाशत्तु भवेद्दण्डः शुभेषु मृगभक्षीषु गर्दवाजाविकानं तु दण्डः स्यात् पञ्चमाशिरः माशिकस्तु भवेद्दण्डस्वसूकरणी पातने भार्यापुत्रश्च दासश्च प्रेक्ष्यो भ्रात्रा च सौदरः प्राप्तापराधास्ताट्यो गोसुराज्ञो वेणुदलेन वा पृष्ठदस्तु शरीरस्य नोक्तमङ्ग कथं चणः अतो अन्यदा तु प्रकरण् प्राप्त्य स्याच्चौरकिल्पिषम् एषो अखिले नाभिहितो दण्डवारुण्यनिर्णयः स्तेन स्यादः स्वप्रवक्ष्यामि विधिं दण्डविनिर्णये परमं यत्नमादिष्टे स्तेनानां निग्रहे नृपः स्तेनानां निग्रहादस्य यशो राष्ट्रं च वर्धते अभयस्य हि यो दाता स पूज्य सततं नृपः सात्रं हि वर्धते तस्य सदैवाभयदक्षिणं सर्वतो धर्मषड्भागो राज्ञो भवति रक्षतः अधर्मादपि षड्भागो भवत्यस्य रक्षतः यदधीते यद्यजते यद्ददाति यदर्शति हि तस्य षड्भागवाग्राज सम्यक् भवति रक्षणात् रक्षन्नद्धर्मेण भूतानि राजा वद्यांश घातयन् यजद अगरगर् यज्ञैः सहस्रशतदक्षिणैः यो रक्षन् बलिमा दत्ते करं शुल्कं च पार्थिवः प्रतिभागं च दण्डं च सद्यो नरकम् व्रजेत् अरक्षितारं राजानां बलिषड्भागकारिणं तमाहु सर्वलोकस्य समग्रमलकारकम् अनपेक्षितमर्यादं नास्तिकं विप्रलोम्बकम् अरक्षितारमत्तारं नृपं विद्याततो गतिम् अधार्मिकं त्रिविन्याये निगृहीणी वाक्प्रयत्नदः निरोधनेन बन्धेन विविधेन वदेन च निग्रहेण हि पापानां साधूनां संग्रहेण च द्विजातयैवैज्ञाभिः पूयन्ते सततं नृपाः क्षन्तव्यं प्रभुना नित्यं क्षिपदां कार्यीनां नृणां बालवृत्तातुराणां च कुर्वदा हितमात्मनः क्षिप्तोऽमर्शयद् यात्तैस्तेन स्वर्गमहीयते यस्वै श्रवण्यान्न क्षमते नरकं तेन गच्छति राजास्तेन न गन्तव्यो मुक्तकेशेन तावता धीमता आचक्षाणेन ततस्तेयमेवं कर्म अस्ति साधिमां स्कन्देनादाय मुसलं लकुणं
வா அப்பீகாதிரம் முசலம் சக்திம் சோபயத்தஸ்தீஷ்ணாமாயசம் தண்டமேவாக சாசனாத்வா விமோக்ஷாத்வாஸ்தேனஸ்தேயாத் விமுச்சதே அசாசித்வாதுதம் ராஜா ஸ்தேனஸ்யாப்னோதி கில்பிஷம் अन्नादे भ्रूणहो माष्टिपत्यौ भार्या अपचारिणी गुरौ शिष्यस्य याज्ञस्यस्तेनो राजनी किल्पिषं राजभिः कृतदण्डास्तु कृत्वा पापानि मानवाः निर्मलाः स्वर्गमायान्ति सन्तः सुकृतिनो यथाः यस्तु रज्जुं गडं कूपाद्धरेद्बिन्द्यास्य यप्रभां स दण्डं प्राप्नुयानुमाशं तच्च तस्मिन् समाहरेत् धान्यं दशभ्य कुम्भेभ्यो गरदोऽभ्यधिकं वदग शेष अप्येकादशगुणं ताप्यस्तस्य च तद् धनं तदा दरी ममेयानं सदा दप्यधिके वदग स्वर्णरजतादीनामुत्तमानं च वाससां पञ्चाशदस्त्वप्यधिकेकस्तच्चेतनमिष्यते शेषे द्वेगादशगुणं मूल्याद्दण्डं प्रकल्पयेत् पुरुषाणां कुलीनानां नारीणां च विशेषतः मुख्यानां चैव रत्नानां हरणे वदमर्गति महापशूनां हरणे शस्त्राणाम् औषधस्य च कालमासात्यकार्यं च दण्डं राजा प्रकल्पयेत् गोषु ब्राह्मणसंस्थासु छुरिजा गायस्तु वेदने पशूनां हरणे चैव सत्यकार्यो अर्धपाधिकः सूत्रकार्पासकिन्वाणां गोमयस्य गुडस्य च तत्क्षीरस्य तक्रस्य पानीयस्य द्रुणस्य च वेणुवैदलपाण्डानां लवणानां तदैव च मृण्मयाणां च करणे मृदो भस्पणयेव च मत्स्यानां पक्षिणां चैव तैलस्य कृतस्य च मांसस्य मुदनश्चैव यस्यान्यत् पशुसम्भवम् अन्येषां चैव मादीनां मद्यानां मोदनस्य च पक्वान्नानां च सर्वेषां धन्मूल्याद्विगुणो समग पुष्पेषु हरिते धान्ये गुल्मवल्लीनगेषु च अन्येष्व परिभूतेषु दण्डकः स्यात् पञ्चकृष्णलः परिभूतेषु धान्येषु शाकमूलफलेषु च निरन्वये शतं दण्डः सान्वये अर्धशतं दमः स्यात् सागसं त्वन्वयवत् प्रसवं कर्म यत् कृतं निरन्वयं भवेस्तयं हृत्वा अपौययते च यत् यत्वेदान्युपक्लुब्धानि द्रव्याणि स्तेनयेन्नरः तमाद्यं दण्डयेद् राजा यश्चाग्निं चोरयेद् गृहाद् येन येन यदाङ्गेन स्तेनो नुषु विचेष्टदेहे तत्तदेव हरेत् तस्य प्रत्यादेशाय पार्थिवः पिता आचार्यकः सुकृत् माता भार्या पुत्र पुरोहितः नादण्ड्यो नाम राज्ञोऽस्ति यः स्वधर्मेण तिष्ठति कार्षापणं भवेद्दण्डयो यत्रान्यः प्राकृतो जनः तत्र राजा भवेद् दण्ड्यः सहस्रमिति धारणाः अष्टापाद्यं तु सूत्रस्य स्थेय भवति कल्पिषं षोडशैव तु वैश्यस्य द्वात्रिंशत् क्षत्रियस्य च ब्राह्मणस्य चतुष्षष्टिः पूर्णं वा अपि शतं भवेत् त्रिगुणा वा चतुष्षष्टिः दद्दोषगुणविद्दिशः वानस्पत्यं मूलफलं दार्वघ्नं जर्दरं तदैव च दृढं च गोप्यो ग्रासाद्दमस्तेयं मणुब्रवीत् यो अदत्तादायिनोऽगस्तात् लिप्सेद ब्राह्मणो धनं याजनाद्यापनेनापि यदा स्तेनस्तदैव सगा त्रिजो अद्वग क्षीणवृद्धिद्वा विविक्षुद्वे च मूलके आददान पर क्षेत्रान्न दण्डं दातुमर्हति असन्धिदानां सन्दादा सन्धिदानां च मोक्षकः दासां वरदकर्ता च प्राप्तः स्यात् चोरकिल्बिषम् अनेन विधिना राजा कुर्वाणस्तेन निग्रहम् यशो अस्मिन् न प्राप्नुयात् लोके प्रेत्य चाणुत्तमं सुखम् ऐन्द्रं स्थानम विप्रेप् सूर्यः सच्चाक्षयमव्ययो नोपेक्षदक्षणमपि राजा साकसिकम् नरं वाग्दुष्टादशीघ्राच्चैव दण्डेनैव च हिंसतः साकसय्य नरकर्ता विज्ञेय पापकृत्तमः
सागसे वर्तमानं तु यो मर्शयति पार्थिवः स विनाशं व्रजत्याशु विद्वेषं चाधिगच्छतीः न मित्रकारणात् राजा विपुलात्वादनगागमात् समोऽसृजत् सागसिकान् सर्वभूतभयापकान् शस्त्रं जिदादिभिर्ग्राह्यं धर्मो यत्रोपरुध्यतेः द्विजातीनां च वर्णानां विप्लवे कालकारिते आत्मनश्च परित्राणे दक्षिणानां च संगरे स्त्रीविप्राप्युपपत्तौ च गृह्णन् धर्मेण न तुष्यति गुरुं वा बालवृद्धौ वा ब्राह्मणं वा बहुश्रुतौ आददायिनमायान्तं हन्यादेव विचारयन् नाददायी पदे दोषो हन्तुर्भवति कश्चनः प्रकाशं वा मन्युस्तं मन्युमृच्छति वरदाराभिमर्शेषु प्रवृद्धान् भ्रून्महीपतिः उद्वेजनकरैर्दण्डैः छिन्नयित्वा प्रभाषयेत् तत्समुक्तो हि लोकस्य जायते वर्णसङ्करः येन मूलकरो अधर्मः सर्वनाशाय कल्पतेः परस्य पत्न्या पुरुषः सम्भाषां योजयन् रगः पूर्वमाक्षारितो दोषैः प्राप्नुयात् पूर्वसाहसम् यस्त्वनाक्षारितः पूर्वं विभाषेत कारणात् न दोषं प्राप्नुयाद्धिकं चिन्नहि तस्य व्यतिक्रमः परस्त्रियं यो अभिवदेद्दीर्थे अरण्ये वने अभिवा नदीनां वा अभिसम्भेदे सङ्ग्रहणमाप्नुयात् उपचारक्रियाकेली स्पर्शो भूषणवाससां सगगट्वा असनं चैव सर्वं सङ्ग्रहणं स्मृतं श्रियं स्पृशेदेशे यस्पृष्टो वा मर्शयेत्तयाः परस्परस्यानुमते सर्वं सङ्ग्रहणं स्मृतम् अब्राह्मणः सङ्ग्रहणे ब्राह्मणान्तं दण्डमर्गति चतुर्नामपि वर्णानां दारागारक्ष्यदमाः सताः भिक्षुकाबन्दिनश्चैव दीक्षिताः कारवस्तदाः सम्भाषणं सकस्त्रीभिः कुर्युरप्रतिपादिताः न सम्भाषां परस्त्रीभिः प्रतिषिद्धः समाचरेत् निषिद्धो भाषमाणस्तु स्वर्णं दण्डमर्गति नैषच्चारणदारेषु विधिर्नात्मोपजीविषु सज्जयन्ती हि ते नारी निर्गूढाश्चारयन्ती च किं चिदेवदूताप्यगः स्यात् सम्भाषां ताभिरारचन् प्रैष्यासु चैकभक्तासु रगप्रवरिजातिषु सो अकामां दूषयेत् कन्यां स सद्यो वदमर्गति सकामां दूषयं सुल्यो न वदं प्राप्नुयान्नरः कन्यां भजन्तीमुत्कृष्टं न किं चिदभिदापयेत् जगन्यं सेवमानां तु संयदां वासयेत् गृहे उत्तमां सेवमानस्तु जगन्यो वदमर्गतिः शुल्कं दद्यात् सेवमानः समामिच्छेत् पिता यदि अभिषज्ञतु यकन्यां कुर्याद्दर्पेण माणवः तस्यासु कर्ते अङ्गुल्यौ दण्डं चार्गति षट्शतं शकामां दूषयं तुल्यो नाङ्गुलिच्छेदमाप्नुयात् त्रिशतं तु दमं दाप्यः प्रसङ्गविनिवृत्तये कन्यैव कन्यां या कुर्यात् तस्याः स्याद्विशतो दमः शुल्कं च द्विगुणं दद्यात् शिवाश्चैवाप्नुयात् दशगा यादु कन्यां प्रगुर्या स्त्री सा सत्यो मौण्ड्यमर्गतिः अङ्गुल्योरेव वाचेदं क्रेणोत्वहणं तथाः भर्तारं लङ्घयेद्यादु स्त्री ज्ञातिगुणदर्पिताः तां सविघातयेत् राजा संस्थाने बहुसंस्थिते उमां संदाहयेत् पावं सैने दप्ताय स अप्यादत्युच्चकाष्टानि तत्र दग्येद पापकृत् संवत्सराभिसत्तस्य दुष्टस्य द्विगिणोदमः व्रात्यया सगसंवासे चाण्डाल्या तावदेव दूः सूत्रो गुप्तमगुप्तं वा द्वैजातं वर्णमावसन्ने अगुप्तमङ्गः सर्वस्वैर्गुप्तं सर्वेण हीयते
वैश्य सर्वस्वदण्डकः स्यात् संवत्सर निरोधतः सहस्रं क्षत्रियो दण्ड्यो मौढ्यं मूत्रेण चार्गतिः ब्राह्मणीं यद्यगुप्तां तु गच्छेतां वैश्यपाद्यो वैश्यं पञ्चशतं कुर्यात् क्षत्रियं तु सहस्रीणम् उभावभीतु तावेव ब्राह्मण्या गुप्तया सगा विप्लुतौ सूत्रवद्दण्ड्यौ दत्तौ यो वा कटाग्निनाः सहस्रं ब्राह्मणो दण्ड्यो गुप्तां विप्रां पलाद्वरजन् सदानी पञ्चदण्ड्यग स्यादिच्छन्द्या सगसङ्गतः मौण्ड्यं प्राणान्तिकं दण्डो ब्राह्मणस्य विधीयते इतरेषां तु वर्णानां दण्डः प्राणान्तिको भवेत् न जादु ब्राह्मणं मन्यात् सर्वपापेष्वपि स्थितं राष्ट्रादयनं बहिः कुर्यात् समग्रधनमक्षरं न ब्राह्मणवदाद् भूयान धर्मो विद्यते भुवि तस्मादस्य वदं राजा मनसो अभि न चिन्तयेत् वैश्यश्च क्षत्रियां गुप्तां वैश्यां वा क्षत्रियो व्रजेत् यो ब्राह्मण्यामगुप्तायां तावुवौ दण्डमर्गतः सहस्रं ब्राह्मणो दण्डं ताप्यो गुप्ते तु व्रजन् शूद्रायां क्षत्रियविशोको साहस्रो वै भवेत्तमः क्षत्रियायां गुप्तायां वैश्ये पञ्चशतं तमः मूत्रेण मुण्ड्यमुच्येत् क्षत्रियो दण्डमेव वा अगुप्ते क्षत्रिया वैश्ये शूद्रां वा ब्राह्मणो व्रजन् सदानि पञ्चदण्ड्यकः स्यात् सहस्रं दन्त्यज स्त्रियम् यस्तेन पुरेणास्ति नान्यस्त्रीगो न दुष्टवाग् न सागसीगदण्डग्नो स राजा शक्रलोकभाग् एतेषां निगृहो राज्ञः पञ्चानां विषये स्वकेके साम्राज्यकृत्सजाद्येषु लोके चैव यशस्करः ऋद्विजं यस्त्यजेत्याज्यो याज्यं शरद्विग्ध्यजेत्यधिः सक्तं कर्मण्यदुष्टं च वयोर्दण्डकः सदं सदं न माता न पिता न स्त्री न पुत्रस्त्यागमर्गतिः तजन्मपतिदानेतान् राज्ञा दण्ड्यकः सदा निषड् आश्रमेषु द्विजातीनां कार्ये विवदतां विदः न विप्रूयान् नृपो धर्मं चिकीर्षन् हितमात्मनः यदा अर्गमेदानप्यच्च ब्राह्मणस्य पार्थिवसान्त्वेन प्रथमय्यादौ स्वधर्मं प्रतिपादयत् प्रतिवेश्यानुवेश्यौ च कल्याणे विंशति द्विजे अर्गा बभो जयन्न विप्रो दण्डमर्गदिमाशगो श्रोत्रियं साधुं भूधिकृत्य स्वभो जयन् तदन्नं द्विगुणं दाप्योगरण्यं चैव माशगम् अन्धो जडपीडसर्पी सद्दत्यास्तवीरश्च यग श्रोत्रियेषूपकुर्वं च न दाप्याग केनचित् करम् श्रोत्रियं व्याधिदार्तौ च बालवृद्धावकिञ्जनो महाकुलीनमाज्यं च राजा सम्पूजयेत् सदा साल्वमलीपळगे श्लक्ष्णे नेजिन्यान्ने जगसनिः न च वासांसि वासोभिर्निर्घरेन्न च वासयेत् तद्दु वायोतसवलं दद्यादेकबलादिकम् अदो अन्यदा वर्तमानो दाप्यो द्वादशकं दमम् शुल्कस्थानेषु कुशलाः सर्वपन्यविचक्षणाः कुर्युरर्गं यतापन्यं तदो विंशं नृपो हरेत् राज्ञः प्रख्यातभाण्डानि प्रतिषिद्धानि यानि च तानि निर्गतो लोभात् सर्वकारं हरेन् नृपः शुल्कस्थानं परिकर्णकाले क्रयविक्रयैः मिथ्यावादी च संख्याने ताप्यो अष्टगुणमध्यायम् आगमं निर्गमं स्थानं तदा वृद्धिक्षयावुभौ विचार्य सर्वपन्यानां कारयेत् क्रयविग्रहयौ पंजरात्रे पक्षे पक्षे अथवा गतेः कुर्वीत चैषां प्रत्यक्षमर्गसंस्थापनं नृपः तुलामानं प्रतीमानं सर्वं च स्यात् सुलक्षितम्
षष्ठु षष्ठु च मासेषु पुनरेव परीक्षयत् पणं यानं तरे दाप्यं पौरुषो अर्धपणं तरे पादं वसुच्च योषिच्च पादार्थं रिक्कः पुमाने पाण्डपूर्णानि यानानि दार्यं दाप्यानि शारदगा रिक्तपाण्डानि यात्किं चेत् पुमां सश्च परीक्षदाग दीर्घात्मनि यदा देशं यदा कालं तरो भवेद् नदीतीरेषु तद्विद्यादिसमुद्रे नास्ति लक्षणं गर्भिणी तु द्विमासीदिस्तदा प्रव्राजितो मुनिः ब्राह्मणलिङ्गिनश्चैव नदाप्यास्तारिगं तरेः यन्नाविगं चित्ताशानं विशीर्ये तापराददः तद्दाशैरेव दातव्यं समागम्य स्वतों सुतः येष नौवायिनामुक्तो व्यवहारस्य निर्णयः दाशापराधस्थो ये दैविके नास्ति निग्रहः वाणिज्यं कारयेत् वैश्यं कुसीदं कृषिमेव च पशूनां रक्षणं चैव दास्यं सूत्रं द्विजन्मनः क्षत्रियं चैव वैश्यं च ब्राह्मणो वृद्धिकर्षितौ विप्रुयादानृशंस्येन स्वानि कर्माणि कारयेत् दास्यं तु कारयन् लोभात् ब्राह्मणः संकृतान् द्विजाने अनिश्चत प्रभावद्याद्राज्यादण्ड्यः सदा निषड् सूत्रं तु कारयेत् दास्यं क्रीदमक्रीदमेव वा दास्याय वै सृष्टोऽसौ ब्राह्मणस्य स्वयंभुवा न स्वामिना निःसृष्टो अभिसूत्रो दास्याद्विमुच्यते निसर्गजं हि तत्तस्य कस्तस्मात् तदा पोहतिः त्वजाकृतो भक्तदासो गृगजगक्रीडदत्रिमौः पैतृको दण्डदासं च सप्तैदे दासयोनेग भार्या पुत्रश्च दासश्च त्रय एवादनाः गास्मृताः यत्ते समधिगच्छन्ति यस्य ते तस्य तद्धनं विस्रब्धं ब्राह्मणः शूद्रात् द्रव्योपादानमाचरेत् न हि तस्यास्ति किं शिस्त्वं भद्रुहार्यधनो हीशः वैश्यसूत्रौ प्रयत्नेन स्वानि कर्माणि कारयेत् दौहिच्युतौ स्वकर्मप्यग क्षोभयेतामिदं जगत् अगन्यगन्यवेक्षेदः कर्मान्तान् वाहनानि च आयव्ययौ च नियता वाकरान् कोशमेव च एवं सर्वाणि मान् राजा व्यवहारान् समापयन् व्यपोज्य किल्पिषं सर्वं प्राप्नोति परमां गतिम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।